ब्रह्म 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 ईश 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 उपक्रमाणाम् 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 बहुविध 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 विमत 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 क्षोध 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 सम्मोदितानाम् सम्मोदितानां सम्मोदितानां सेवायै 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 देवतानां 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 दनुजकुल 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 रिपोः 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 पिण्डिकादि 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 अङ्गभाजाम् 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 तत् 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 धाम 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 अन्तसीमा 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 विभजन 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 विधये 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 मान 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 दण्डायमाना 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 भूमानं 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 भूयसा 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 वह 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 दिशतु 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 दशशती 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 भास्वराणां भास्वराणां भास्वराणाम् अराणाम् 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 ब्रह्मेशोपक्रमाणाम् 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 बहुविधविमत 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 क्षोधसम्मोदितानाम् क्षोधसम्मोदितानां क्षोधसम्मोदितानां सेवायै देवतानाम् सेवायै देवतानां सेवायै देवतानां दनुजकुलरिपोः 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 पिण्डिकाद्यङ्गभाजाम् पिण्डिकाद्यङ्गभाजां पिण्डिकाद्यङ्गभाजां तत्तद्धामान्तसीमा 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 विभजनविधये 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 मानदण्डायमाना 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 भूमानं भूयसावो भूमानं भूयसावो भूमानं भूयसावो दिशतु दशशती दिशतु दशशती दिशतु दशशती भास्वराणामराणाम् भास्वराणामराणां भास्वराणामराणां ब्रह्मेशोपक्रमाणाम् बहुविधविमतक्षोधसम्मोदितानाम् ब्रह्मेशोपक्रमाणां बहुविधविमतक्षोधसम्मोदितानां ब्रह्मेशोपक्रमाणां बहुविधविमतक्षोधसम्मोदितानां सेवायै देवतानाम् दनुजकुलरिपोः पिण्डिकाद्यङ्गभाजाम् सेवायै देवतानां
दनुजकुलरिफोः पिण्डिकाद्यङ्गभाजां सेवायै देवतानां दनुजकुलरिफोः पिण्डिकाद्यङ्गभाजाम् तत्तद्धामान्तसीमा विभजनविधये मानदण्डायमाना तत्तद्धामान्तसीमा विभजनविधये मानदण्डायमाना तत्तद्धामान्तसीमा विभजनविधये मानदण्डायमाना भूमानं भूयसा वो दिशतु दशशती भास्वराणामराणाम् भूमानं भूयसा वो दिशतु दशशती भास्वराणामराणाम् भूमानं भूयसा वो दिशतु दशशती भास्वराणामराणाम् ब्रह्मेशोपक्रमाणां बहुविधविमतक्षोदसम्मोदितानां सेवायै देवतानां दनुजकुलरिपोः पिण्डिकाद्यङ्गभाजां तत्तद्धामान्तसीमा विभजनविधये मानदण्डायमाना भूमानं भूयसा वो दिशतु दशशती भास्वराणामराणाम्